गणेशमञ्जरीस्तोत्रम्। सद्गुरुगजास्य वाणी चरणयुगाम्बोरुहेषु मद्वद्दयं सततं द्विरेफलीलां करुणामकरन्द लिप्सया तनुतां कल्याणं नः क्रियासु कटतटविकलध्याननीरप्रवाहो नन्मादङ्ग्रगारवारावितनिखिल जगन्मण्डलस्येषसूनोः प्रत्यूहध्वान्तराशि प्रमथन शुचिककालीनमध्याह्नभानोः वामाश्लिष्टप्रियस्य प्रणतदुरितदुर्दन्तिनः सत्कटाक्षाः सिन्दूरबन्धुरमुखं सिन्दूरमाद्यं नमामि शिरसाहं वृन्दारकमुनिवृन्दकं संसेव्यं विघ्नशैलदम्बोलम् आघोरणा अंकुशमेत्य हस्ते गजं विशिच्छत्त इति प्रतास्ति पञ्चास्य सूनुर्गज एव हस्ते धृत्वाङ्कुशं भाति विचित्रमेतत् लोके हस्ततले समेत्य हि सृणिं शिक्षन्त आघोरणाः स्तम्भक्रीडमिति प्रथा किल जनैः संश्रूयते दृश्यते धृत्वा स्वीयशयेङ्कुशं मतविहीनोऽयं निरादोरणः चित्रं पश्यत राजतीह विबुधा पञ्चास्य सूनुर्गजः खगप पूजितसच्चरणाम्बुजं खगपशास्त्र बवोष्टिततुन्दकं कवनसिद्ध्याभिलाष्या ह्रमाश्रये कवनदीक्षितमादिगजाननं गगनचारिभिरञ्जितपादुकं करधृताङ्कुश पाशसुमोदकं जितपतङ्गरुचिं शिवयोर्मुदं ददतमादिगजाननमाश्रये नागाननस्य जठरे निबद्धोऽयं विराजते विनिर्गतो यथा नागो नाभ्यदो भुवनाद्वहिः प्रलम्बारिमुखस्तुल्यं जगदालम्बकारणं लम्बिमुक्तालताराजलम्बोदरमहं भजे गजेन्द्रवदनं हरिप्रमुखदेवसम्पूजितं सहस्रकरतेजसं सकललोककामप्रदं दयारसमदोदक स्त्रुवदुभौ कटौ बिभ्रतं नमामि शिरसा सदा शृणिविभूषितं विघ्नपम् गण्डस्रवत्सच्व मदप्रवाहं गङ्गाकटाक्षार्कसुतायुतश्च दिक्ष्णाचले गुप्तवहत् सरस्वती युतोऽयमाभाति गजप्रयागः दन्तेनः नटः स्वपुरतोऽङ्गगणरिङ्खमणान् प्राञ्जालिकेक्षण वतामिति सूचयन् सन् मत्पादतामरसभबम्बारमानसानां जिहाङ्गणेज गृहिणीं खलु नाटयामि पिनाकि पार्वती मुखारविन्द भास्करायितं वराभयाङ्कुशादिमान् प्रफुल्लकाञ्चसन्निभैः करैर्दधानमानमुत्सुतीक्ष्णबुद्धिदायकं समस्तविघ्ननाशकं नमाम्यहं विनायकम् अन्तराय गिरिकृन्तनवज्रं दन्तकान्तिसुविभासितलोकं चिन्तनीयमनिशं मुनिवृत्तैः चिन्तयामि सततं गणनाथं मुक्तिवधूवरेणोत्सुकलोको रक्तिमशाश्वत आशु विहाय भक्तियुतो स्मरणपूजितमूर्ते शक्तिगणेशमुदार्चति हि त्वां यत्पादपङ्कजमतीव सुपुण्यपाकाः सम्पूजयन्ति भवसागरतारणार्थं तं पार्वतीशो मुखाब्जः सहस्रभानुं वन्दे समस्तविषयाञ्चितमावहन्तं गण्डप्रदेश विगलन् मदनीरपानमत्ताद्विरे फमधुरस्वर दत्तकर्णं विघ्नाद्रिभेदशतकोटिमुमादि गुर्वोः वक्त्रांज भास्कर गणेशमहं नमामि गणेशोऽयं सूचयति मद्द्रष्टानां ददे श्रियम् अश्वपूर्णां रथमद्यां हस्तिनादप्रबोधिनां पुरेन्दुकोपयुक्तदन्ति सान्त्वनेततारकाः उत स्मितांशु संस्यो दिने दिने विजृम्भितः उत्तोतमङ्गनिसृतान् कुम्भसम्भवा इति गणेशकण्ठतारक भवन्ति संशयास्पदं मदङ्गचर्खाणां
भवेज्जानुदग्नो भवाम्बोधिरित्येतमर्थं विवक्षुः करो जानुयुग्मे निधाया विरास्ते पुरः श्रीगणेश कृपावारिराशिः लोके धनाढ्यो धनिनः करोति स्वपादमूलेत जनान् दरिद्रान् त्वं पाशयुक्तोऽपि पदाम्बजनम्रान् पाशैर्विमुक्तान् किमु युक्तमेतत् हे रम्भमदीयचित्तहरिणं ह्यत्यन्तलोलं मुदा धावन्तं विषयाख्युदुःखफलदारण्येनु धावन्नहं श्रान्तो नास्ति बलं ममास्य हनने ग्राह्येऽपि वा तद्भवान् कृत्वास्मिन् परिपातु मां करुणया शार्दूलर्विक्रीडितम्।